वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मनः आनन्दम् शान्तिसमृद्ध्यमृतम् इति प्राचीनयोग्योपास्मान् पृथिव्यन्तरिक्षं ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अधाध्यात्मम् प्राणो व्यानो पान उदानः समानः चक्षुस्रोत्रमनो वाक्पग चर्म आगस्तग्निष्णावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् पां वा इदं सर्वम् सर्वम् ओमित्येतदनुकृति अश्नवाभ्यो श्रावयन्ति ओमिति सामानि गायन्ति ओगं सोमिति शस्त्राणि सगुंसन्ति ओमित्यध्वर्यः प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसूति ओमित्यग्निहोत्रमनुजानासीत् ओमिति ब्राह्मण प्रभक्षन्नाः ब्रह्मोवा प्रवादीति ब्रह्मैवोवाप्नोति मधुवातारकायते मधुं चरन्ति सिन्धवः माद्वीर्नः सन्पोषधीः मधुनक्तमुषोषसु मधुमत्पार्थिमधुं रजः
मधुद्योरस्तुरपिता मधुमान्नो वनस्पतिर्मधुमागुमस्तु सूर्यः माध्वीर्गावो भवन्तु नः। वाद्यम् सत्यञ्च स्वाध्याय प्रवदनेता तपश्च स्वाध्याय प्रवदनेता दमश्च स्वाध्याय प्रवदनेता शमश्च स्वाध्याय प्रवदनेता अग्नयश्च स्वाध्याय प्रवदनेता अग्निहोत्रञ्च स्वाध्याय प्रवदनेता अतिथयश्च स्वाध्याय प्रवदनेता मानुषञ्च स्वाध्याय प्रवदनेता प्रजातस्वाध्याय प्रवदनेता प्रजनश्च स्वाध्याय प्रवदनेता प्रजातिश्च स्वाध्याय प्रवदनेता सत्यमिति सत्यवताराधीतरः तप इति तपो नित्यः पौरुषृष्टिः स्वाध्याय प्रवदने ये वेति न कोमोद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रेरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनी भस्ममृतमस्मि द्रविणगुं सवज्रसो सुवेदामृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनं वेदमनोच्चार्योऽन्ते वासिनमनुषास्ति सत्यं वद धर्मं चरा स्वाध्यायान्मा प्रमदः आचार्याय
प्रियन्दनमावृत्य प्रजानन्दं माव्यवच्छेत्सीः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भोज्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि द्वयोपास्यानि नो इतराणि एके चास्मच्छेयापुंसो ब्राह्मणाः एकान्वयाशनेन प्रश्नसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् धिया देयम् संहिता देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणः सन्मर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अथाभ्याख्यातेषु एतत्र ब्राह्मणः सन्मर्षिणः युक्ता आयुक्ताः अलूक्षा धर्मकामास्युः यदा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषद् एष तनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रश्यं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशं हृदमवादिशं सत्यमवादिशं तन्मामावीद तद्भक्तारमावीद आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोतुपरम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्मात् वा एतस्मादात्मन आकाशस्तम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अभ्य पृथिवी पृथिव्या ओषधयः
अन्नात् पुरुषः स वा एष पुरुषो नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं बुद्धं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात् वै प्रजा प्रजायन्ते याकाश्च पृथिवीश्रुताः अथो अन्नेनैव जीवन्ति अतेन तपीयन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते सर्वं वेदेन्द्रमाप्नुवन्ति येन ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते व्याजात्यान्यन्येव वर्धन्ते आद्यतेऽस्ति च भूतानि तस्मात् अन्नं तमुच्यतमिति तस्मात् वायेतस्मान्नरतमयात् अन्योऽन्तर आत्मा प्राणमयः पद्यम्
तेनेष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदता अन्वयं पुरुषविदः तस्य प्राण एव शिरः यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवीमुच्चं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवानुप्राणन्ति मनुष्याः पशवः प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वं वेन्नमाप्नुवन्ति सर्वमेव आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते तस्यैष एव शारीर आत्मा पूर्वस्य तस्मात् वायेतस्मात् प्राणमयात् अन्योऽन्तर आत्मा मनोमयः तेनेष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदता अन्वयं पुरुषविदः तस्य यजुरेव शिरः दक्षिणपक्षः सामोत्तरपक्षः आदेश आत्मा अथर्वाङ्गिरसंकोच्चं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्यमनसा सह आनन्दं ब्रह्मणो विद्वान् न विभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वायेतस्मात् मनोमयात् अन्योऽन्तर आत्मा विज्ञानमयात् तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदता अन्वयं पुरुषविदः तस्य स्कन्धेव शिरः हृदं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महत्पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते अकर्माणि तनुते पिता विज्ञानं देवाः सर्वे ब्रह्मज्ञेष्ठमुपासते विज्ञानं ब्रह्मचेद्वेदा तस्माज्ञेन प्रमाद्यते
कृत्वा सर्वान् कामान् समुच्चयति तत्केन एव शारीर आत्मा यः तस्मात् विज्ञानमयात् अन्यान्तर आत्मा आनन्दमयः तेनैव पूर्णः सवायेन पूर्णमिद एव अस्य पूर्णमिदः अन्वयः पूर्णमिदः अस्य प्रियमेव विरः मोदो दक्षिणपक्षः प्रमोदोत्तरपक्षः आनन्द आत्मा पृथिवीगुच्छं प्रदृष्टा तदप्येतश्लोको भवति असन्नेव स भवति असद्ब्रह्मेति चेतवेद अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्दतो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्यात् अधातो न प्रश्नाः उदा विद्वानमुल्लोकं प्रेत्य नद्धनगच्छति विद्वानमुल्लोकं प्रेत्य कड्ढस्तमश्नुदा बहुस्यां प्रजायेति तदबोधम्यता तदपस्तप्त्वाम् इदगुं सर्ववर्षदाम् याञ्जलिसङ्किच्छा तद्भृत्वान् तथैवानुप्राविशते असध्येन प्राविशते अदनुप्रविश्य सत्यञ्च भवत् निरुक्तञ्च